इमां मे अग्ने समिधं जुषस्वेळस्पदे प्रति हर्या घृताचीम्। वर्ष्मन् पृथिव्याः सुविधत्वे अह्नामूर्ध्वो भव सुक्रतो देवयज्या। आदेवानामग्रया वेहयातु न रासंसो विश्वरूपेभिरश्वैः। ऋतस्य पथा नमसा मियेधो देवेभ्यो देवतमः सुषूदत्। शश्वत्तममीरते दूत्याय हविष्मन्तो मनुष्यासो अग्निम्। वसिष्ठैरस्वैः सुवृता रथेना देवान् वक्षिनिषदेवहोता। विप्रथताम् देवजुष्टम् तिरश्चा दीर्घम् राध्मासुरभिभूत्वस्मे। अहेलता मनसा देवबर्हिरिन्द्रज्येष्ठाङ्गुसतो यक्षि देवान्। दिवो वासानुस्पृशतावरीय पृथिव्या वामात्रया विश्रयध्वम्। उशतीर्द्वारो महिला महद्भिर्देवं रथं रथयुर्धारयध्वम्। देवी दिवो दुहितरासु शिल्पे उषासानक्ता सदतां नियोनौ। आवां देवास उशते उशन्त उरौ सीदन्तु सुभगे उपस्थे। ऊर्ध्वो ग्रावा बृहदग्निः समिद्धः प्रियाधामान्यदीतेरुपस्थे। पुरोहिता मृत्विजा यज्ञे अस्मिन् विदुष्टराद्रवीणमायजेथाम्। तिस्रो देवेर्बर्हिरिदं वरीय आसीदचकृपावस्योनम्। मनुष्वद्यज्ञं सुधीता हवीं शीला देवी घृतपादी जुषन्त। देवस्तुष्टर्यद्धजारुत्वमानड्यदङ्गीरसामभवस्व चाभूः। स देवानां पाथ उपप्रविद्वानुसंयक्षिद्रविनोदः सुरत्नाः। वनस्पते रसनया नियूया देवानां पाथ उपवक्षि विद्वान्। स्वदादिदेवः कृणवद्धवीं शपथां द्यावा पृथिवी हवं मे। आग्नेव हवरो न इन्द्रं दिवो मरुतो अन्तरिक्षात्। सीदन्तु बर्हिर्विश्वायत्रा स्वाहा देवामृता मादयन्ताम्। बृहस्पते प्रथमं वाचो अग्रं यत्प्रैरनामधेयं दधानाः। यदेषां श्रेष्ठं यदधिप्रमासीत् प्रेणाददेषां निहितं गुहाभिः। सक्तोमिपतिता पुनः पुनन्तो यत्र धीरा मनसा वाचमक्रत। अत्रा सखायः सख्यानि जानते भद्रैरां लक्ष्मीर्निहिताधिवाचि। यज्ञेन वाचः पादवीयमायन्तामन्वविन्दन् प्रविष्टाम्। तामाभृत्याव्यदधः पुरत्रातां सप्तरेभा अभिसन्नवन्ते। उतत्वः पश्यन्न ददर्शवाचमुतत्वः शृण्वन्न शृणोत्येनाम्। उतत्वस्मै तन्वा अम्बिसस्रे जायेव पत्यमुशती सुवासाः। उतत्वं सख्ये स्थिरवीतमाहुर्नैनं यन्वन्त्य विवादीनेषु। अधेन्वाचरति माययैषवाचं शुश्रुवान् अफलामपुष्पाम्। यस्तित्याज सचिविधं सखायं न तस्य वाच्यपि भागो अस्ति। यदीं शृणोत्यलकं शृणोति न हि प्रवेद सुकृतस्य पन्थाम्। अक्षण्वन्तः कर्णवन्तः सखायो मनोजवेष्वसमा बभूवुः। आजघ्नाद उपकक्षाद उत्वे भस्नात्वा उत्वे ददृश्रे। हृदा दष्टेषु मनसो जवेषु यद्ब्राह्मणाः संयजन्ते सखायः। अत्राह त्वं विजाहुर्वेद्याभिरोह ब्रह्माणो विचरन्तु त्वे। इमे येनार्वाङ्नपरश्चरन्ति न ब्राह्मणासो न सुते करासः। तजेते वाचमभिपद्य पापया शिरीस्तन्त्रम् तन्वते अप्रजज्ञयः। सर्वे नन्दन्ति यशसागतेन सभासाहेन सख्या सखायः। किल्बिषस्पृत्तिदृढनिर्ह्येषामरम् हितो भवति वाजीनाय। ऋचान्तः पोषमास्ते पुष्पाङ्गायत्रम् वो गायति सक्वरीषु। ब्रह्मा त्वो वदति जातविद्यां यज्ञस्य मात्रां विमिमीत उत्त्वः। भद्रं नो अपि वादयमनाः। ॐ हरिः ॐ। देवानानुभजञ्जाना प्रवोचामि उक्थेषु दस्यमानेषु यः पश्चादुत्तरे युगे। ब्रह्मणस्पतिरेतासङ्कर्मारायिवाधमत्। देवानां पूर्वे युगे सतः सदा जायत। देवानां युगे प्रथमे सतः सदा जायत। तदा सा अन्वजायन्त तदुत्तानपदस्परि। भूर्जज्ञवुत्तानपदो भुव आसा अजायन्त। अदितेर्दक्षो अजायत दक्षाद्वदितिः परि। अदितिर्यजनिष्टदक्षया दुहिता तव। तां देवा अन्वजायन्त भद्रा अमृतबन्धवः। यद्देवा अधस्व निले सुसंरब्धा अधिष्ठत। अत्रा वो नृत्यतामिव तीव्रो रेणुरपायत। यद्देवा यदयो यथा भुवनान्यपिन्वत। अत्रा समुद्रागूढमासूर्यमजभर्तन। अष्टौ पुत्रासो अदितेर्ये जातास्तन्वा अस्परि। देवाङ्गुपप्रैः सप्तभिः परामार्ताण्डमास्यत्। सप्तभिः पुत्रैरदितिरुपप्रैः पूर्व्यम् युगम्। प्रजायै मृत्यवे त्वत्पुनर्मार्ताण्डमाभरत्। जनिष्ठा उग्रः सहसेतुराजमन्द्रवोजिष्ठो बहुलाभीमानः। अवर्धन्निन्द्रम् मरुतश्चिदत्र माता यद्वीरम् दधनद्धनिष्ठा। गृहोरिषत्ता वृसनीचिदेवैः पुरुषंसेन वावृधुष्ट इन्द्रम्। अभिवृते पतामहापदेन भान्तात्प्रापित्वादुदारन्दगर्भाः। विश्वादेपादा प्रयज्जिघास्य वर्धन्वादाः उदये चितत्र। त्वमिन्द्रधाराभृगान् सहस्रमासन्दधिषे अस्मिनावृत्याः। समानातो निरुपायासि यज्ञमाना सत्या सख्याय वक्षि। वसाव्यामिन्द्रधारयः सहस्राश्विना सूरदधुर्मघानि। मन्दमानऋतादधिः प्रजायै सखीभिरिन्द्रयिभिरेभिरर्थम्। आभिर्हिमाया उपदस्युमागान्निरप्रतम्रावपत्तमांसि। सनामानादिद्वदयोऽन्यस्मा अवाहन्निन्द्र उषसो यथानाः। विश्वैरागच्छः सखीभिर्निकामैः साकम् प्रतिष्ठा हृद्या जगन्ध। त्वञ्जगन्धनमोचिम्मखस्यम् दासम् गृह्णानरिषाये विमायम्। त्वञ्जगर्थमनवेस्योनान् पथो देवत्राञ्जसेवयानान्। त्वमेतानि वप्रिषे विनामेशान इन्द्रदधिषे गभस्तौ। अनुत्वा देवाश्रवसा मदन्त्युपरि बुध्नान् बलिनश्चकर्थ। चक्रम् यदस्यात्त्वानिषत्तमुदो तदस्मै मद्विच्छद्यात्। पृथिव्यामदीषितम् यदोधः पयोगोष्वदधावोषधीषु। अश्वादियायेति यद्वदन्त्योजसो जातमुदमन्ययेनम्। मन्योरीयाय हन्येषु तस्थौ यतः प्रजज्ञ इन्द्रो अस्य वेद। वयः सुपर्णा उपसेदुरिन्द्रं प्रियमेधा ऋषयो नाधमानाः। अपध्वान्तमोर्णुहि पूर्धि चक्षुर्मुमुध्यास्मान्निध एव बद्धान्। वसूनां वाचर्कृषय्यक्षन्धिया वा यज्ञैर्वा रोदस्योः। अर्वन्तो वाजेन इमन्तः सादौ वनुं वाजे शुश्रुणं शुश्रुतोधुः। हवयेषामसुरो नक्षसद्यां श्रवस्यता मनसा निंसतक्षाम्। चक्षाणा यत्र सुविताय देवा द्यौर्न वारेभिः कृणवन्तः स्वैः। इयमेषामृतानां गीः सर्वदा ये कृपणन्तरत्नम्। धियं च यज्ञं च साधन्तस्ते नो धान्तु वसव्या अमलानि। आदत्त इन्द्रायवः पनन्ताभिय पूर्वं गोमन्तम् त्रिवृत्सान्। सकृत्स्वा अय्ये पुरुपुत्रां महीं सहस्रधारां बृहतीं दुदुक्षणन्। शचीवैन्द्रमवसे गणध्वमनानदं दमयन्तं पृतन्योन्। भुक्षणं मघवानं सुवृक्तिं भर्तायो वज्रं नर्यं पुरुक्षुः। यद्वावानपुरुतमं पुराकालावृत्रहेन्द्रो नामान्यप्राः। अचेयप्रासहस्पतिस्वान्यदीमुष्मसि कर्तवेकरत्तत्। प्रसुव आपो महिमानमुत्तमं कारुर्वोचादिसदने विवस्वतः। प्रसप्तसप्तत्रेधागिचक्रमप्रसृत्वरीणामतिसिन्धुरोजसा। प्रतेरदद्वरुणो जातवे पथः सिन्धो यद्वाजाम् अभ्यद्रवस्त्वम्। भूम्या अधिप्रवदायासि सानूनायदेषामग्रम् जगतामिरज्यसि। दिविस्वनो यतते भूम्यो पर्यनन्तम् दुष्टमुदीयर्ति भानुना। अभ्रादिव प्रस्तनयन्ति वृष्टयः सिन्धर्यदेति वृषभो नरोरूपत्। अभित्वा सिन्धोऽसि सुमन्नमातरो भास्रा अर्षन्ति पयसेव धेनवाः। राजेव युद्ध्वानयसि त्वमित्सृजौ यदा सामग्रम् प्रवता विनक्षसि। इमं मे गङ्गे यमुने सरस्वति सुदृस्तोमं सजता परुष्ण्या। असिज्ञामरुद्वृते विदस्वजार्जीकीये शृणुह्या सुषोमया। सितासीते सरिते यत्र सङ्गते तत्राप्लुतासो दिवमुत्पतन्ति। देवैः तन्वा अम्बिसृजन्ति धीरास्ते जनासो अमृतत्वं भजन्ते। दृष्टामया प्रथमं यातवे सजोः सुसत्त्वा रसया स्वेत्यात्या। त्वं सिन्धो गुभया गोमतीं क्रमं मे हत्वा सरथं याभिरीयसे। यजीत्ये नीरसति महित्वा परित्रयांसि भरते रजांसि। अदब्धा सिन्धोरपसामपस्तमास्वानचित्रावपूषीव दर्शता। स्वस्वा सिन्धुः सुरथा सुवासा हिरण्ययी सुकृता वाजिनीवती। पूर्णावती युवतिः शीलमावत्युदाधीवस्ते सुभगा मधुवृधम्। सुखं रथं युयुजे सिन्धुरश्विनं तेन वाजं सनिषदस्मिन्नाजौ। महान्यस्य महिमापनस्य ते दब्धस्य स्वजसो विरप्सिनाः। आवरञ्जसऊर्जां व्यक्तिष्विन्द्रं मरुतो रोदसी अनक्तन। उभे यथा नो अहानी स चाभुवा सदःसदो परिवस्यात बुद्धिता। तदश्रेष्ठं सवनं सुनोदनात्यो न हस्तयतो अद्रिः सोदरि। इदध्या अर्यो अभिभूतिपौंसं महोराजे चित्तरुते यदर्वतः। तदिध्यस्य सवनं विवेरपो यथा पुरामनवे गातुमश्रेत्। भो अन्नसित्वाष्ट्रे अस्वनिर्निजेमध्वरेष्वध्वराङ्गाधिश्रयोः। अपहत रक्षसो भङ्गुरावतस्कभायदनिर्ऋतिं सेददामतिम्। आ नो रयिं सर्ववीरं दुनोतन देवाव्यं भरत श्लोकमद्रयः। दिवश्चिदा वोमवर्तरेभ्यो विभ्वनाचिदा स्वपस्तरेभ्यः। वायोश्चिदा सोमरभस्तरेभ्योऽग्नेश्चिदर्यपितृकृत्तरेभ्यः। भुरन्तु नो यशसस्तोत्वन्धसो ग्रावानो वाचा दिविता दिवित्मता। नरो यत्र दुहते काम्यं मध्वा घोषयन्तो अभितो विधस्तुराः। शृण्वन्ति सोमं रथिरासो अद्रयो निरस्य रसं कविषो दुहन्ति ते। दुहन्त्यूधरुपसेचनायकं नरो हव्यानमर्धयन्त आसभिः। एतेन रस्वपसो अभूतन इन्द्राय सुनथ सोममद्रयः। वामं वामं वो दिव्याय धाम्ने वसु वसुवः पार्थिवाय सुन्वते। अभ्रपृषो न वाचा प्रुषा वसु हविष्मन्तो न यज्ञाविदानुषाः। सुमारुतन्न ब्रह्माणमर्हसे गणमस्तोष्येषान्न शोभसे। श्रिये मर्यासो अञ्जीन्द्रकृण्वत सुमारुतन्न पूर्वीरतिक्षपाः। दिवस्पुत्रासयेतानयेतिरादित्यासस्ते अक्रानवावृधो। प्रये दिवः पृथिव्यानवर्गणात्मनादिविज्रे अभ्रान्न सूर्याः। पाजस्वन्दो न वीराः परस्य वो रिषादसो न मर्याः अभिद्यवः। युष्माकं बुध्ने अपान्नयामानिविधर्यतिलमहीश्रधर्यति। विश्वप्सुर्यज्ञो अर्वागयं सुवः प्रयस्वन्तो न सत्रा च आगत। यूयं धूर्षप्रयुजो न रश्मिभिर्ज्योतिष्मन्तो न भासाव्युष्टिषु। सेनासो न श्रेयसो रिषादसः प्रवासो न प्रसीदासः परिप्रुषाः। प्रयद्वहद्धे मरुतः परागाद्यूयं महः संवरणस्य वस्वाः। विदानासो वसवोराध्यस्याराच्चिद्वेषस्सनुतर्यूयोत। यबुदृची यज्ञे अध्वरेष्ठा मरुद्भ्यो न मानुषो ददासत्। रेवत्सवयो दधते सुवीरं स देवानामपि गोपीठे अस्तु। ते हि यज्ञेषु यज्ञिया सभूमा आदित्येन नाम्ना सम्भविष्ठाः। तेनो वन्दुरथदोर्मनीषां महश्च यामन्नध्वरे च गानाः। विप्रासो न मन्नाभिस्वाद्यो देवाभ्यो न यज्ञे स्वप्नासः। राजानो न चित्रासु सन्दृशाः क्षितीनां न मर्या अरेपसाः। अग्निर्नये भ्राजसा रुक्मवक्षसो वातासो न स्वयुजः सद्यभूतयः। प्रज्ञातारो न ज्येष्ठाः सुनीतयस्तु शर्माणो न सोमा ऋतय्यते। वातासो न ये धुना योजिघत्नवोऽग्नीनां न जिह्वा विलोकिनाः। वर्मन्वन्तो न योधाश्विनीवन्तः पितॄणां न संसाः सुरातयाः। रथानां न ये रासनाभयोजिगीवांसो न शूराः अभिद्यवः। हरेयवो न मर्याधृतपृषोभिस्वर्तारो अर्कन्न सुष्टुभाः। अश्वासो न ये ज्येष्ठास आसवो दिधिषवो न रक्षः सुदानवः। आपो न निम्नैरुदभिर्जिगत्नवो विश्वरूपा अङ्गीरसो न सामभिः। रावाणो न सूरयः सिन्धुमातर आदर्दिरासो अद्रयो न विश्वः। शिशूलानक्रीडयस्सु मातरो महाग्रामो न यामन्नुदद्विषा। उषसान्न केतवोऽध्वरश्रियस्वभञ्जवो नाञ्जभिर्व्यस्विदन्। सिन्धवो न ययियो भ्राजदृष्टयः परावतो न योजनानि मिमिरे। भागान्नो देवाः कृणुता सुरत्नानस्मान् स्तोतॄन्मरुतो वावृधानाः। अधि स्तोत्रस्य सख्यस्य गात सनाद्दिवो रत्नधेयानि सन्ति। अपश्यमस्य महतो महित्वममर्त्यस्य मर्त्यासु विक्षु। नानाहनो विभृते सम्भरेते असिन्वती बप्सती भूर्यत्तः। गुहा शिरो निहितमृधकक्षी असुन्वन्नत्ति जिह्वया वनानि। अत्राण्यस्मै पद्भिः सम्भरन्त्युत्तानहस्ता नमसाधि विक्षु। प्रमातुः प्रतरम् गुह्यमिच्छन् कुमारो न वीरुधः सर्पदुर्वीः। ससन्न पक्वमविदच्छुचन्तम् रिक्वांसम् रिप उपस्थे अन्तः। तद्वामृतम् रोदसी प्रब्रवीमि जायमानो मातरा गर्भो अत्ति। नाहम् देवस्य मर्त्यस्तिकेताग्निरङ्गविचेताः सप्रचेताः। यो अस्मान्नं दृष्ट्वा आदधात्याद्यैर्घृतैर्जुहोति पुष्यति। तस्मै सहस्रमक्षभिर्विचक्षेऽग्ने विश्वतः प्रत्यङ्गसि त्वम्। किं देवेषत्यजयेनश्च कर्ताग्ने पृच्छामि नु त्वामविद्वान्। अक्रीडन् क्रीडन् हरिरत्तवेदन् विपर्वसश्च कर्तगामी वासिः। विशोचो अश्वान्ये नेजारिजीदिभीरसनाभिर्गृभीतान्। रक्षते मित्रो वसुभिः सुजातः समान् वृधे पर्वभिर्वावृधानः। अग्निः सत्यम् वाजम् भरम् ददात्यग्निर्वीरम् श्रुत्यम् कर्मनिष्ठाम्। अग्निरोदसी विचरत्समञ्जन्नग्निर्नारीम् वीरकुक्षिम् पुरन्धिम्। अग्नेरत्नसस्समिदस्तु भद्राग्निर्महीरोदसी आविवेश। अग्निरेकम् चोदयत्समत्स्वग्निर्वृत्राणि दयते पुरूणि। अग्निर्हत्यम् जरदः कर्णमाभाग्निरध्यो निरागधज्जरोधम्। अग्निरत्निम् घर्मवोरक्ष्यदन्तरग्निर्मेधम् प्रजया सृजत्सम्। अग्निर्धाद्रवीणम् वीरवेदा अग्निर्वृषिम् यः सहस्रासनोति। अग्निर्दिवि हव्यमाददानाग्नेर्धामानि विभृता पुरुत्रा। अग्निमुक्तैर्विरजो विह्वयन्तेऽग्निर्नरो यामानि बाधितासाः। अग्निं वयो अन्तरिक्षे वदन्तोऽग्निः सहस्रापरीयादिगोणाम्। अग्निं विषयीलते मानुषीर्या अग्निं मनोरो विजाताः। अग्निर्गान्धर्वीं पथ्यामृतस्याग्नेर्गव्योतिर्घृताविषत्ता। अग्नये ब्रह्म रिभवस्तदक्षरग्निं महामावोचामासु मृत्युम्। अग्ने प्रावचरितारं यविष्ठाग्ने महिद्रवीणमायजस्व। यजिमा विश्वा भुवनानि यह्वदृढिर्होदान्यसीदत्पितानाः। स आशिषा द्रवीणमिच्छमानः प्रथमच्छदवराम् आविवेश। किं स्वीदासीदधिष्ठानमारम्भानम् कथमस्वित् कथासीत्। यतो भूमिम् जनयन् विश्वकर्मा विद्यामौर्णोन्महिना विश्वचक्षाः। विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात्। सम्बाहुभ्याम् धमादिसम्पदत्रैर्या वा भूमी जनयन् देव एकाः। किं स्विद्वनङ्गवृक्षासयतोऽद्या वा पृथिवी निष्ठचक्षुः। मनीषिणो मनसा पृच्छते तद्यदद्यधिष्ठद्भुवनानि धारयन्। या ते धामानि परमाणि या पमाया मध्यमा विश्वकर्मन्नुते मा। शिक्षा सखिभ्यो हविषस्वधावः स्वयं यजस्वधन्वम् वृधानः। विश्वकर्मन् हविषा वा वृधानः स्वयं यजस्व पृथिवीमुतद्याम्। मुह्यम् त्वन्ये अभितो जनास इहास्माकम् मघवा सूरिरस्तु। वाचस्पतिं विश्वकर्माणमूतये मनोजुवं वाजे अद्या हुवेम। स नो विश्वानि हवनानि जोषद्विश्वशम्भूरवसे साधुकर्मा। चक्षुषः पिता मनसा हि धीरो घृतमेने अजनन्नम्नमाने। यदेदन्ता अददृहन्त पूर्व आदिद्द्यावापृथिवी अप्रथेताम्। विश्वकर्मा विमना आद्विहाया धाता विधाता परमोत संदृक्। तेषामिष्टानि समिषा मदन्ति यत्रा सप्तऋषीन्पर एकमाहुः। यो नः पिता जनिता यो विधाता धामानि वेद भुवनानि विश्वा। यो देवानां नामधा एक एव तं सम्प्रश्नं भुवना यन्त्यन्या। त आयजन्त द्रविणं समस्मा ऋषयः पूर्वे जरितारो न भूना। असूर्ते रजसि निषत्ते ये भूतानि समकृण्वन्निमानि। परो दिवा पर एना पृथिव्या परो देवेभिरसुरैर्यदस्ति। कं स्विद्गर्भं प्रथमं दध्रापो यत्र देवाः समपश्यन्त विश्वे। तमिद्गर्भं प्रथमं दध्रापो यत्र देवाः समगच्छन्त विश्वे। अजस्य नाभावध्येकमर्पितं यस्मिन् विश्वानि भुवनानि तस्थुः। न तं विदाधयिमान्यद्युष्माकमन्तरं बभूव। निहारेण प्रावृता जल्प्या चासु कृपमुक्थदासश्चरन्ति। यस्ते मन्यो विधद्वज्रसायकसह ओजः पुष्यति विश्वमानुषक्। साह्यामदा समार्यं त्वया युजा सहस्कृतेन सहसा सहस्वता। मन्युरिन्द्रो मन्युरेवास देवो मन्युर्होता वरुणो जातवेदाः। मन्युं विषयीलते मानुषीर्याः पाहि नो मन्यो तपसा सजोषाः। अभीहि मन्यो तपसस्तवीयान् तपसा युजा विजहि शत्रून्। अमित्रः वृत्रः दस्युहा च विश्वावसोऽन्याभरात्पन्नाः। त्वं हि मन्यो अभिभूत्योजा स्वयम्भूर्धामो अभिमादिषाहः। विश्वदर्शनिःसहो निःसहावानस्मास्वोजः पृतनासु देहि। अभागः सन्नपरेतो अस्मि तव क्रत्वा तविषस्य प्रचेतः। तन्वा मन्यो अक्रतुर्जिहीलाहं स्वातनोर्वरदेयाजमेहि। अयं ते अस्म्युपमे शर्वान् प्रतीचीनः सहुरे विश्वधारः। मन्यो वज्रिन्नभिमामावृत्सहनावदस्योऽमृतवोऽध्यापेः। अभिप्रेहि दक्षिणतो भवामेधा वृत्राणि जङ्घना बभूरि। जुहोमि ते धरुणं मध्वो अग्रमुभावुपां सुप्रथमा विभाव। त्वया मन्यो सरथमारुजन्तो हर्षमाणासो धृषितामरुत्वः। यज्ञेषवायुधा संसिधानाभिप्रयन्तु नरो अग्निरूपाः। अग्निरेव मन्यात्यहितः सहस्रसेनानीर्नः सहुरे हूतयेधि। हत्वा यशत्रोन्विभजस्व वेदवोजो मिमानो विमृधो नुदस्व। सहस्रमन्यो अभिमातिमस्मे रुजन् मृणन् प्रमृणन् प्रेहि शत्रून्। उग्रन्ते पाजो नन्वारुरुद्रे वशीवसं नयस एकजत्वम्। एको बहूनामसि मन्यपीडितो विषं विसंयुधये संसीसाधि। अकृत्तरुत्वया युजा वयं द्युमन्तं घोषं विजयाय कृण्महे। विशेषकृतिन्द्रयुवानवब्रवो ओस्माकं मन्यो अधिपा भवेह। प्रियन्ते नाम सहुरे गृणीमसि विद्मातमुत्संयत आपभूथ। आभूत्या सहजा वज्रसायकसहो बिभर्षविभूत उत्तरम्। क्रत्वा नो मन्यो सह मेध्येधि महाधनस्य पुरुहूत संसृजि। संसृष्टम् धनमुभयम् समाकृतमस्मभ्यम् दत्ताम् वरुणश्च मन्युः। धियम् दधाना हृदयेषु शत्रवः पराजितासो अपनिलयन्ताम्। सत्येनोत्तभिदा भूमिः सूर्येणोत्तभिदा द्यौः। ऋतेनादित्यास्तिष्ठन्ति दिवि सोमो अधिसृतः। सोमेनादित्या बलिनः सोमेन पृथिवी मही। अथो नक्षत्राणामेषामुपस्थे सोम आहितः। सोमम् मन्यते परिवान् यत्सम् बिंसन्त्योषधिम्। सोमञ्जम् ब्रह्माणो विदुर्न तस्यास्नादिकश्चन। आच्छद्विधानैर्गुपितो गार्हतैः सोमरक्षितः। ग्राम्णामिच्छृण्वन्तिष्ठसि न ते अस्मादिपार्थिवः। यत्त्वा देवप्रपिबन्ति तदाप्यायसे पुनः। वायुः सोमस्य रक्षिता समानां मास आकृतिः। रैभ्यासीदनुदेयीनाराशंसीन्योजनी। सूर्याया भद्रमिद्वासो गाथयैति परिष्कृतम्। चित्तीरामुपबर्हणम् चक्षुरा अभ्यञ्जनम्। द्यौर्भूमिः आसीद्यदिरात् सूर्यापतिम्। सोमा आसन् प्रतिधयः कुरीरम् छन्दमोपसः। सूर्याया अश्विनाः वराग्निरासीत् पुरोगवः। सोमो वधूजुरभवदश्विनास्तामुभावरा। सूर्यां यत्पत्ये संसन्तीं मनसा सविता ददात्। मनो अस्य अन आसीद्यौरासीदुदच्छतिः। शुक्रावरड्वाहावास्तां यदयात् सूर्यागृहम्। ऋक्सामाभ्यामभिहितौ गावौ ते सामनावीतः। श्रोत्रम् ते चक्रे आस्तां त्रिविपन्थाश्चराचरः। शुची ते चक्रे जात्याभ्यानो अक्षाहतः। अनो मनस्वयम् सूर्यारोहत्प्रजतिपतिम्। सूर्याया वहतुः प्रागात् सवितायमवासृजत्। अघासो हन्यन्ते गावोऽर्जुन्याः पर्युह्यते। यदश्विना पृच्छमानावजातम् त्रिचक्रेण वहतुम् सूर्यायाः। विश्वे देवा अनुतद्वामजानन् पुत्रः पितराववृणीतभूषा। यदयातम् शुभस्पतीमलेयम् सूर्यामुप वैकम् चक्रम् वामासीत् पदेष्ट्राय तस्थतुः। द्वे ते चक्रे सूर्ये ब्रह्माण ऋतुसावीदुः। अथैकम् चक्रम् यद्गुहा तदद्धातयद्वीदुः। सूर्यायै देवेभ्यो मित्राय वरुणाय च। ये भूतस्य प्रचेदस इदम् तेभ्यो करन्नमाः। पूर्वापरम् च रतो माययैतौ शिशो क्रीडन्तौ परियातो अध्वरम्। विश्वान्यन्यो भुवनाभिचष्ट ऋतो गणनाभिदधज्जायते पुनः। नवो नवो भवति जायमानोऽह्नाम् केतुर्षदामेत्यग्रम्। भागम् देवेभ्यो विदधात्यायन् प्रचन्द्रमास्तिरते दीर्घमायुः। सुखिम् सुखम् सल्बलिम् विश्वरूपम् हिरण्यवर्णम् सुवृतम् सुचक्रम्। आरोहसूर्ये अमृतस्य लोकम् स्योनम् प्रत्ये वहतुम् कृणुष्व। उदेष्वासपदीपदीखे एषा विश्वावसुम् नमसा गीर्भिरेण। अन्यामिच्छ विदृढतम् यत्तामुसरे भागो जनिषातस्य विद्धि। उदीर्ष्वादो विश्वावसो नमसेळामहे त्वा। अन्यामिच्छ प्रभर्व्या हंसम् जायाम् पत्यासुज। अनक्षराऋजवः सन्तु पन्थायेभिः सखा योजन्ति नो वरेयम्। स समर्यमा सम्भगो नो निनीयात्सञ्जास्पत्यं सुयममस्तु देवाः। क्रत्वा मुञ्चामि वरुणस्य पाशाद्येन त्वाबध्नाः सविता सुशेवः। ऋतस्य योनौ सुकृतस्य लोकेऽरिष्टां त्वा सह पत्या दधामि। प्रेतो मुञ्चामि नामुतः सुबद्धाममुतस्करम्। यथेयमिन्द्रमीढ्वः सुपुत्रा सुभगासति। पूषा त्वेतो नयतु हस्तगृह्याश्विना त्वा प्र वहतां रथेन। गृहान् गच्छ गृहपत्नी यथासो वशिनी त्वं विदथमा वदासि। इह प्रियं प्रजया ते समृध्यतामस्मिन् गृहे गार्हपत्याय जागृहि। येना पत्या तन्वं संसृजस्वाधा जिव्री विदथमा वदाथः। नीललोहितं भवति कृत्या शक्तिर्व्यज्यते। एधन्ते अस्या ज्ञातयः पतिर्बन्धेषु बध्यते। परादेयितामुल्यं ब्रह्मभ्यो विभजा वसु। कृत्यैषा पद्वती भूत्या जाया वीशते पतिम्। अश्रीरा तनूर्भवति रुशती पापयामुया। पतिर्यद्वध्वो वाससा स्वमङ्गमभिधित्सते। ये बध्वश्चन्द्रं वहतुं यक्ष्मायन्ति जनादनु। पुनस्तान् यज्ञिया देवा नयन्तु यद आगताः। मा विदन्परिपन्थिनो य आसीदन्ति दम्पती। सुगेभिर्दुर्गमतीतामभद्रान्तरादयः। सुमङ्गलीरियं वधूरिमां समेत पश्यत। सौभाग्यवस्यै दत्त्वा याथास्तं विपरेतन। दृष्टमेतत्कटुकमेतदपाष्ठवद्विषवन्नैतदत्तवे। सूर्यायो ब्रह्मा विद्यात् स यद्वाधूयमर्हति। आशसनं विशसनमथो अधिविकर्तनम्। सूर्यायाः पश्य रूपाणि तानि ब्रह्मा तु शुन्धति। गृह्णामि ते सौभगत्वाय हस्तं मया पत्या जरदष्टिर्यथासाः। भगो अर्यमा सविता पुरन्धिर्मह्यं त्वा दुर्गार्हपत्याय देवाः। तां पूषन् क्षिपतमामेरयस्य यस्यां बीजं मनुष्या आवपन्ति। यान ऊरुकुशती विश्रया देयस्यामुशन्तः प्रहरामसेपम्। तुभ्यमग्रे पर्यवहन् सूर्यां वहतुना सह। पुनः पतिभ्यो जायां दा अग्ने प्रजया सह। पुनः पत्नीमग्निरदादायुषा सह वर्चसा। दीर्घायुरस्यायः पतिर्जीवादिशरदः शतम्। सोमः प्रथमो विविदे गन्धर्वो विविद उत्तरः। तृतीयो अग्निष्टे पतिस्तुरीयस्ते मनुष्यजाः। सोमो ददद्गन्धर्वाय गन्धर्वो दददग्नये। रयिं च पुत्रांश्चादादग्निर्मह्यमथो इमाम्। इहैव स्तम्मावियौष्टं विश्वमायुर्व्यश्नुतम्। क्रीडन्तौ पुत्रैर्नप्तृभिर्मोदमानौ स्वे गृहे। आनः प्रजां जनयतु प्रजापतिराजरसाय समानत्पर्यमा। अधुर्मङ्गलीः पतिलोकमावीशसन्नो भवद्विपदे सञ्चतुष्पदे। अघोरचक्षुरपदिघ्नेधि शिवा पशुभ्यः सुमनाः सुवर्चाः। वीरसोर्देवकामास्यो नाशन्नो भवद्विपदे सञ्चतुष्पदे। इमां त्वमिन्द्रमेढ्वस्तु पुत्रां सुभगान् कृणु। दशास्यां पुत्रानादेहि पतिमेकादशं कृधि। सम्राज्ञी श्वशूरे भव सम्राज्ञी श्वश्वां भव। अनान्तरि सम्राज्ञी भव सम्राज्ञी अधिदेवृषु। समञ्जन्तु विश्वे देवाः समापो हृदयानिनौ। सम्मातरिश्वा सन्धाता समुदेष्ट्री दधातु नौ। अभिषवा भववर्षाणि शतं साघ्रन्तु सुव्रता। तेजस्वी च यशस्वी च धर्मपत्नी पतिव्रता। जनयद्बहुपुत्राणि मा च दुःखं लभेत्क्वचित्। भर्ता ते सोमपा नित्यं भवेद्धर्मपरायणः। अष्टपुत्रा भवत्पञ्च सुभगा च पतिव्रता। भर्तश्चैव पितुर्भ्रातुर्हृदयानन्दिनी सदा। इन्द्रस्य तु यथेन्द्राणी श्रीधरस्य यथा श्रिया। शङ्करस्य यथा गौरी तद्भर्तुरपि भर्तरी। अत्रेर्यथानुसूया स्याद्वसिष्ठस्याप्यरुन्धती। कौशिकस्य यथा सती तथा त्वमपि भर्तरि। ध्रुवैधि पोष्यामयि मह्यं त्वादाद्बृहस्पतिः। मया पत्या प्रजावती सञ्जीव शरदः शतम्। भद्रं नो अपि वादय मनः। ओ हरिः ओ। विगितोदोदृक्षतनेन्द्रम् देवमामंसत। यत्रावददृढाकविरर्यः पुष्पेषु मत्सरा विश्वस्मादिन्द्रमुत्तरः। पराहीन्द्रधावसि वृषाकपेरदिव्यचीः। नो अह प्रविन्दस्यन्यत्र सोमपीतये विश्वस्मादिन्द्रमुत्तरः। किमयं त्वां वृषाकपिश्चकार हरितो मृगः। यस्मा गिरस्यसि दुन्वा अर्यो वा पुष्टिमद्वसु विश्वस्मादिन्द्रमुत्तरः। यमिमं त्वं वृषाकपिं प्रियमिन्द्राभिरक्षसि। स्वान्वस्य जम्भिषदपि कर्णे वराहयुर्विश्वस्मादिन्द्रमुत्तरः। प्रिया कष्टानि मे कपिर्व्यक्ताव्यदूदुषत्। शिरोन्वस्य राविषं न सुगं दुष्कृते भुवं विश्वस्मादिन्द्रमुत्तरः। नमः श्रीसुभदत्तरा न सुयासूतरा भुवत्। नमः वीयसी न सत्युक्ष वीयसी विश्वस्मादिन्द्रमुत्तरः। उभे अम्बसुलाभिगे यथेवाङ्गभविष्यति। भसन्मे अम्बदक्षि मे शिरो मे वीवहृष्यति विश्वस्मादिन्द्रमुत्तरः। किं सुबाहो स्वङ्गुरे पृथुष्टो पृथुजाघने। किं सूरपत्निनस्तमभ्यमेषु विडाकविं विश्वस्मादिन्द्रमुत्तरः। अवीरामिव मामयं सरारुरभिमन्यते। उदाहमस्मि वीरनीन्द्रपत्नी मरुत्सखा विश्वस्मादिन्द्रमुत्तरः। संहोत्रं स्म पुरा नारी समानं वावगच्छति। देधाऋतस्य वीरिणीन्द्रपत्नी महीयते विश्वस्मादिन्द्रमुत्तरः। ओ।